वर्णमिति सुवर्णम् वयसा बृहन्तम् बृहन्तमिति बृहन्तम् तेन वयं पतेम ब्रध्नस्य विष्टपकं सुवः सुवो रुहाणा अधिनागे नाग उत्तमे उत्तमयुज्युतमे इमौ ते पक्षावजरौ अजरौ पदत्रिणो याभ्यागुं रक्षागुंसि रक्षागस्य अपहगुंसि अपहगस्यग्ने अपहगुंसीत्यपहगुंसि अग्नित्यग्ने ताभ्यां पदेम सुकृतामिति सुकृताम् उल्लोकम् लोकं यत्र ऋषयः प्रथमजा इति प्रथमजाः ये पुराणाः इति पुराणाः चिदसि असि समुद्रयोनिरिन्दुः समुद्रयोनिरिति समुद्रयोनिः इन्दुर्दक्षः दक्षश्येनः ऋतावेत्युतवा हिरण्यपक्षः शकुनः हिरण्यपक्ष इति हिरण्यपक्षः शकुनो भुरण्यर्महान् सधस्थे ध्रुवः सधस्थ इति सधस्थे ध्रुव आनिषत्तः निषत्त इति निषत्तः नमस्ते ते अस्तु विश्वस्य तिष्ठसि श्रित इति श्रितः समुद्रे ते हृदयमन्तः अन्तरायुः आयुर्द्यावा पृथिवी भुवनेषु द्यावा पृथिवी इति द्यावा पृथिवी भुवनेष्वर्पिते अर्पिते इत्यर्पिते उद्नो दत्तो उदधिं भिन्द भिन्द दिवः पर्जन्यादन्तरिक्षाय अन्तरिक्षात् पृथिव्यास्ततः ततो नो वृष्ट्यावत अवदेत्यवत दिवो मूर्धासि पृथिव्या ओषधीनामित्यौषधीनाम् विश्वायुः शर्मा विश्वायुरिति विश्व आयुः
सप्रथा सप्रथा नमः सप्रथा इति सप्रथा नमस्पथे पथ इति पथे येन ऋषयः ऋषयस्तपसा तपसा सत्रम् सत्रमासत आसतेन्धानाः इन्धाना अग्निम् अग्निगुं सुवः सुवरा भरन्तः आभरन्त इत्याभरन्तः तस्मिन्नः अहन्ये निदधे दधे नागे नागे अग्निम् अग्निमेतम् एतय्यम् यमाहुः आहुर्मणवः मणवस्तेर्नबर्हिषम् स्तेर्नबर्हिषमिति स्तेर्नबर्हिषम् तम् पत्नीभिरनो अनुगच्छेम गच्छेम देवाः पुत्रैः पुत्रैर्भ्रातृभिः भ्रातृभिरुत भ्रातृभिरिति भ्रातृभिः उत वा हिरण्यैः हिरण्यैरिति हिरण्यैः नागम् गृह्णानाः सुकृतस्य लोके सुकृतस्येति सुकृतस्य लोके तृतीये पृष्ठे पृष्ठे अधिरोचने रोचने दिवः दिव इति दिवः आवाचः वाचो मध्यम् मध्यमरुहत् अरुहद्भुरण्युः भुरण्युरय अयमग्निः अग्निः सत्पतिः सत्पतिश्चेकितानः सत्पतिरिति सत्पतिः चेकितान इति चेकितानः पृष्ठे पृथिव्याः पृथिव्या निहितः निहितोत विद्युतत् निहित इति निहितः तविद्युतदधस्पदम् अधस्पदम् कृणुते अधस्पदमित्यधः पदम् कृणुते ये पृतन्यवः पृतन्यव इति पृतन्यवः अयमग्निः अग्निर्वीरतमः वीरतमो वयोधाः वीरतम इति वीरतमः वयोधा सहस्रियः वयोधा इति वयः धाः सहस्रियो दीप्यतामप्रयुच्छन् अप्रयुच्छन्नित्यप्रयुच्छन् बिभ्राजमानः शरीरस्य बिभ्राजमान इति विभ्राजमानः शरीरस्य मध्ये प्रयात यात दिव्यानि धाम धामेति धाम प्रच्यवध्वम् च्यवध्वमनो प्रयात याताग्ने अग्ने पथः पथो देवयानान् कृणध्वम् देवयानानिति देवयानान् कृणध्वमिति कृणध्वम् अस्मिन् सधस्थे सधस्थ इति सधस्थे उत्तरस्मिन् विश्वे उत्तरस्मिन्नित्युत्तरस्मिन् विश्वे देवाः यजमानश्च सीदतेति सीदत येन सहस्रम् वहसि
वहसि येन येनाग्ने अग्ने सर्ववेदसमिति सर्ववेदसं तेनेमं इमं यज्ञं नः नो गः वह देवयानः देवयानो यः देवयान इति देवयानः य उत्तमः उत्तम इत्युत्तमः बुद्ध्यस्वाग्ने अग्ने प्रतिजागृहि जागृह्येनम् एनमिष्टापूर्ते इष्टापूर्ते सन् इष्टापूर्ते इष्टापूर्ते सगुं सृजेथामयम् अयं च चेति च पुनः पितरं युवानमन्वादागुंसीत् त्वयि अन्वादागुंसीदित्यनो आदागुंसीत् त्वयि तन्तुमेतम् एतमित्येतम् अयन्ते ये योनिरित्वियः ऋत्वियो यतः यतो जातो अरोचथा इत्यरोचथाः तञ्जानन्नग्ने आरोह अथानः नो वर्धया रयिमिति रयिम् महाग्ने अग्ने वर्चो विहवेष्वस्तु विहवेष्विति विहवेषु अस्तु वयम् वा तनुवम् पुषेमेति पुषेम मह्यन्नमन्ताम् प्रदिशश्चतस्रः प्रदिश इति प्रदिशः चतस्रस्त्वया अध्यक्षेण पृतनाः अध्यक्षेणेत्यधीक्षेण पृतना जयेमेति जयेम मम देवाः एवा विहवे सन्तु विहव इति विहवे सन्तु सर्व इन्द्रावन्तो मरुतः इन्द्रावन्त इतीन्द्रावन्तः मरुतो विष्णुः विष्णुरग्निः अग्निरित्यग्निः ममान्तरिक्षमुरु गोपमस्तु अस्तु मह्यम् वातः पवताम् कामे अस्मिन्नित्यस्मिन् मयि देवा द्रविणमा यजन्ताम् मयि आशीरस्तु आशीरित्याशीः अस्तु मयि देवहूतिरिति देवहूतिः दैव्या होतारा वनिषन्त पूर्वेरिष्टाः अरिष्टाः स्याम तनुवा सुवीरा इति सुवीराः मह्यं यजन्तु मम यानि हव्याकूतिः आकूतिः सद्या आकूतिरित्याकूतिः सद्या
मनसः मनसो मे अस्तु अस्त्वित्यस्तु येनो मानि निगान् कथमत् चनाहम् अहं विश्वे देवासः देवासो अधिवोचत वोचता मे मयि मे देवी षडुर्वीरिति षटे उर्णः न कृणोत विश्वे देवासः देवास इह वीरयध्वमिति वीरयध्वम् हास्महि प्रजया प्रजयेति प्रजया मा तनोभिर्मा रधामद्विषते सोमराजन्निति राजन् अग्निर्मन्युम् प्रतिनुदन् प्रतिनुदन्निति प्रतिनुदन् पुरस्तादग्धः अदग्धो गोपाः इति गोपाः पाहि नः न त्वमिति त्वम् प्रत्यञ्चो यन्तु निगुतः पुनः निगुत इति निगुतः पुनस्ते अमैषा चित्तम् प्रबुधेति प्रबुधा नेषदिति नेषत् धाता धातॄणाम् भुवनस्य यः यस्पतिः पतिर्देवम् देवगम् सवितारमभिमातिषाहमित्यभिमाति साहम् इमै यज्ञमश्विना अश्विनो उभा बृहस्पतिर्देवाः पान्तु यजमानम् न्यर्थादिति अर्थात् उरुव्यचाः नो महिषः शर्म यगुंसदस्मिन् हवे पुरुहूतः पुरुहूत इति पुरुहूतः पुरुक्ष्विति पुरुक्षो सनः नः प्रजायै हर्यश्व प्रजाया इति प्रजायै हर्यश्व मृडया हर्यश्वेति हरि अश्व मृडयेन्द्र इन्द्रमानः नो रीरिषो मा पराजाः गाविति दाः येनः नः सपत्नाः अपते ते इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् बाधामहे तानि वसवो रुद्रादित्या उपरिस्पृशमित्युपरिस्पृशम् मोग्रम्
उग्रम् चेत्तारम् चेत्तारमधिराजम् अधिराजमक्रन् अधिराजमित्यधिराजम् अक्रन्नित्यक्रन् अर्वाञ्चमिन्द्रम् इन्द्रममुतः अमुतो हवामहे हवामहे यो गोजिते गोजिद्धनजिते गोजिदिति गोजिते धनजिदश्वजिते धनजिदिति धनजिते अश्वजिद्यः अश्वजिदित्यश्वजिते यदि यः इमन्नः नो यज्ञम् यज्ञम् विहवे विहवे जुषस्व विहव इति विहवे जुषस्वास्य अस्य कुर्मः कुर्मो हरिवः हरिवो मेदिनम् हरिव इति हरिवः मेदिनम् त्वा चेतित्वा अग्नेर्मन्वे मन्वे प्रथमस्य प्रथमस्य प्रचेतसः प्रचेतसोऽयम् प्रचेतस इति प्रचेतसः यम् पाञ्चजन्यम् पाञ्चजन्यम् बहवः पाञ्चजन्यमिति पाञ्चजन्यम् बहवः समिन्धते समिन्धत इति समिन्धते विश्वस्याम् विशि विशि प्रविविशिवागुंसम् प्रविविशिवागुंसमीमहे प्रविविशिवागुंसमिति प्रविविशिवागुंसम् ईमहे सः सनः नो मुञ्चतो मुञ्चद्बगुंहसः अगुंहस इत्यगुंहसः यस्येदम् इदम् प्राणते प्राणम् निमिषते प्राणदिति प्राणते निमिषद्यते निमिषदिति निमिषते यदेजति एजति यस्य यस्य जातम् जातम् जनमानम् जनमानम् च केवलम् केवलमिति केवलम् स्तौम्यग्निम् अग्निम् नाथितः नाथितो जो हवीमि सः सनः नो मुञ्चतो मुञ्चद्बगुंहसः अगुंहस इत्यगुंहसः इन्द्रस्य मन्ये मन्ये प्रथमस्य प्रथमस्य प्रचेतसः प्रचेतसो वृत्रघ्नः प्रचेतस इति प्रचेतसः वृत्रघ्नस्तोमाः वृत्रघ्न इति वृत्रघ्नः स्तोमा उपमाम् मामुपागुः उपागुरित्युप आगुः यो दासुषः दासुषः सुकृतः सुकृतो हवम् सुकृत इति सुकृतः हवमुप उपगन्ताः गन्तासः सनः नो मुञ्चतो मुञ्चद्बगुंहसः अगुंहस इत्यगुंहसः यः सङ्ग्रामम् सङ्ग्रामम् नयति सङ्ग्राममिति सङ्ग्रामम् नयति संवशी वशी युधे युधे यः यः पुष्टानि पुष्टानि सगुंसृजति सगुंसृजति त्रयाणि सगुंसृजतीति संसृजति त्रयाणीति त्रयाणि स्तौमीन्द्रम् इन्द्रम् नाथितः नाथितो जो हवीमि सः सनः नो मुञ्चतो मुञ्चद्बगुंहसः अगुंहस इत्यगुंहसः मन्वे वाम् मित्रावरुणा मित्रावरुणा तस्य मित्रावरुणेति मित्रावरुणा तस्य वित्तम् वित्तगुं सत्यौजसा सत्यौजसा दृगुंहणा सत्यौजसेति सत्य ओजसा दृगुंहणाय
यन्नुदेथे नुदेथे इति नुदेथे या राजानगुं सरथम् सरथं याथः सरथमिति सरथम् याथ उग्राता तानः नो मुञ्चतमागसः आगस इत्यागसः यो वागुं रथरुजुरश्मिः सत्यधर्मा ऋजुरश्मिरित्यजुरश्मिः सत्यधर्मामिथु सत्यधर्मेति सत्यधर्मा मिथुश्चरन्तम् चरन्तमुपयाति दूषयन् उपयातीत्युपयाति दूषयन्निति दूषयन् स्तौमि मित्रावरुणा नाथितः मित्रावरुणेति मित्रावरुणा नाथितो जोहवीमि तौ नः नो मुञ्चतमागसः आगस इत्यागसः वायोः सवितुर्विदधानि मन्महे यौ यावात्मन्वते आत्मन्वद्विभृतः आत्मन्वदित्यात्मन्वते बिभृतो यौ च रक्षतः रक्षत इति रक्षतः यौ विश्वस्य परिभू बभूवतुः परिभू इति परिभू बभूवतुस्तौ नः नो मुञ्चतमागसः आगस इत्यागसः उपश्रेष्ठाः श्रेष्ठा नः न आशिषो देवयो आशिष इत्याशिषः देवयोर्धर्मे अस्थिरन्नित्यस्थिरन् स्तौमि वायुगुं सवितारन्नाथितः नाथितो जोहवीमि तौ नः नो मुञ्चतमागसः आगस इत्यागसः रथितमौ रथीतमाविति रथितमौ रथीनामह्वे ऊतये शुभम् गमिष्ठौ सुयमेभिरिति सुयमेभिः अश्वैरित्यश्वैः ययोर्वान् देवौ देवेष्वनिशितम् अनिशितमोजः अनिशितमित्यनिशितम् ओजस्तौ नः नो मुञ्चतमागसः आगस इत्यागसः यदयातम् वहतुगुं सूर्यायास्त्रिचक्रेण सगुंसदम् त्रिचक्रेणेति त्रिचक्रेण सगुंसदमिच्छमानौ सगुंसदमिति संसदम् इच्छमानावितीच्छमानौ स्तौमि देवावश्विनौ अश्विनौ नाथितो जोहवीमि तौ नः नो मुञ्चतमागसः आगस इत्यागसः मरुताम् मन्वे अधिनः नो ब्रुवन्तु प्रेमा इमाम् वाचम् विश्वामवन्तु विश्वे
इति विश्वे आशो न हुवे हुवे सुयमाने सुयमानूतये सुयमानिति सुयमाने ऊतयेते तेनः नो मुञ्चन्तु मुञ्चन्त्वेन सह येन स इत्येन सह दिग्ममायुधम् आयुधम् वीडितम् वीडितगुं सहस्वते सहस्वद्दिव्यम् दिव्यगुं श्रद्धः श्रद्धः पृतनासु पृतनासु जिष्णु जिष्णुमिति जिष्णु स्तौमि देवान् देवान् मरुतः मरुतो नाचितः नाचितो जोहवीमि तेनः नो मुञ्चन्तु मुञ्चन्त्वेन सह येन स इत्येन सह देवानां मन्वे मन्वे अधिनः नो ब्रुवन्तु ब्रुवन्तु प्रेमाम् इमाम् वाचम् विश्वामवन्तु अवन्तु विश्वे विश्व इति विश्वे आशो न हुवे हुवे सुयमाने सुयमानूतये सुयमानिति सुयमाने ऊतयेते तेनः नो मुञ्चन्तु मुञ्चन्त्वेन सह येन स इत्येन सह यदिदम् माभिशोचति अभिशोचति पौरुषेयेन अभिशोचतीत्यभिशोचति पौरुषेयेन दैव्येन दैव्येनेति दैव्येन स्तौमि विश्वान् देवान् देवान्नाथितः नाथितो जोहवीमि तेनः नो मुञ्चन्तु मुञ्चन्त्वेन सह येन स इत्येन सह अनुनः अद्यानुमतिः अनुमतिरित्यनुमतिः अन्विते इदनुमते अनुमतरित्यनुमते त्वं वैश्वानरः वैश्वानरो नः न ऊर्जा पृष्टो दिवि ये अप्रथेताम् ये इति ये अमितेभिरोजोभिः ओजोभिरित्योजःभिः ये प्रतिष्ठे ये इति ये प्रतिष्ठे अभवताम् प्रतिष्ठे इति प्रतिष्ठे अभवताम् वसूनामिति वसूनाम् स्तौमिद्या वा पृथिवी नाथितः या वा पृथिवी नाथितो जोहवीमि तेनः ते इति ते नो मुञ्चतमगुंहसः अगुंहस इत्यगुंहसः उर्वी इत्युर्वी रोदसी वरिवः रोदसी इति रोदसी वरिवः कृणोतम् क्षेत्रस्य पत्नी इति पत्नी अधिनः नो ब्रूयातमिति ब्रूयातम् स्तौमिद्या वा पृथिवी नाथितः या वा पृथिवी नाथितो जोहवीमि तेनः ते इति ते नो मुञ्चतमगुंहसः अगुंहस इत्यगुंहसः यत्ते ते भय
पुरुषत्रा पुरुषत्रायविष्ठ पुरुषत्रेति पुरुषत्रा यविष्ठा विद्वागुंसः अविद्वागुंसश्चक्रमा चक्रमा कच्छन चनागः आगजित्यागः कृधीषु स्वस्मान् अस्माकम् अदितेरनागाः अनागाभि येनागुंसि शिश्रथः शिश्रथो विश्वगग्ने अग्नयुत्यग्ने यथा घदते तद्वसवः वसवो चित्पदी सीताममुञ्चत अमुञ्चता यजत्राः इति यजत्राः अस्मत्प्रमुञ्च मुञ्चावि यगुंहः अगुंहः प्रातावि अतार्यग्नेः अग्ने प्रतरान्नः प्रतरामिति प्रतराम् नायुः आयुरित्यायुः ॐ सावित्राणि जुहोति प्रसूत्यै चतुर्गृहीतेन प्रसूत्यादिति प्रसूत्यै चतुर्गृहीतेन जुहोति चतुर्गृहीतेनेति चतुर्गृहीतेन जुहोति चतुष्पादः पशवः चतुष्पाद इति चतुष्पादः पशवः पशूनेव अपरुन्धे रुन्धे चतस्रो दिशः दिक्षो दिक्ष्वेव एव प्रतिष्ठति छन्दागुंसि देवेभ्यो अक्रामण्ण नवः वो अभागानि हव्यं वक्ष्याम इति तेभ्यः चतुर्गृहीतमधारयन् चतुर्गृहीतमिति चतुर्गृहीतम् अधारयन् पुरोणवाक्यायै याज्यायै इति पुरः अनुवाक्यायै याज्यायै देवतायै वषट्कारायेति वषट्काराय चतुर्गृहीतम् जुहोति चतुर्गृहीतमिति चतुर्गृहीतम् जुहोति छन्दागुंस्येव तत्प्रीणाति तान्यस्य अस्य प्रीतानि देवेभ्यः हव्यं वहन्ति यं कामयेत पापीयान् स्यादिति एकैकं तस्य तस्य जुहुजादाहुतिभिरेव आहुतिभिरित्याहुतिभिः अपगृह्णाति पापीयान् भवति यं कामयेत वसीयान् स्यादिति सर्वाणि तस्य अनुद्रुत्य जुहुयादाहुत्या आहुत्यैव
अभिक्रमयति क्रमयति वसीयान् वसीयान् भवति भवत्यथो अथो यज्ञस्य अथो यज्ञथो यज्ञस्यैव एवैषा एषाभिक्रान्तिः अभिक्रान्तिरेति अभिक्रान्तिरित्यभिक्रान्तिः एति वै वा एषः एष यज्ञमुखात् यज्ञमुखादुध्याः यज्ञमुखादिति यज्ञमुखात् प्रध्यायः योऽग्नेः अग्नेर्देवतायाः देवतायामेति येत्यष्टौ अष्टावेतानि वेदानि सावित्राणि भवन्ति भवन्त्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रः गायत्रोऽग्निः विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवाः यतः क्षरन्ति सिन्धवः तासां त्वा सर्वासागं रुचा अभिषिञ्चामि वर्चसा समुद्र इवासि गह्मना सोम इवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभुः अपायोद्रवणे रसः तमहमस्मामुष्यायनाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मौ रसः तमहमस्मामुष्यायनाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्यायनाय पुष्यैः प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्यायनाय आयुषे दीर्घायुत्वाय गृह्णामि हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् ॐ